आयस्मे तुदे विश्वतः भवाजस्य सङ्गते आप्या आयस्मेतुदे विश्वतः सोमरुष्णीयं भवाजस्य सङ्गदे शिवलिङ्गरोमिणे श्री नमः गोक्षीरेण स्तया अध्यो यातं न वध्यामि सद्यो यादाय वै नमो नमः भवेव भुवेव वेणादिवेव स्वमाम्भोद्भुवाय नमः वामदेवाय नमो ज्येष्ठाय नम श्रेष्ठाय नमो रुद्राय नमः नमक्कालाय नवःकलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतनमनाय नमो स्वस्य वाजिनः दुराभिनोमुखा आकर्तणायूपुं जधारिषद नमः साम्भास्तवयामि मूलमन्त्रेण शुद्धो पादुःपस्वदिव्याय जन्मने स्वाधुरिन्द्राय वेदुनाम्ने आवाताडनवस्थलान्तपुवना ब्रह्माण्ड महाविश्वरा ज्योतिष्पाणिकलिङ्गमोडविलसत्पूर्णेन्दुवान्तामृतै हस्तोकावृतमेकवारमनुजं रुद्रानुवाकाञ्जवन् ध्याये देसिद्धये द्रोपनं कण्ठे कालाकवर्दाचकलाश्चण्डकोदण्डहस्ता का त्रिक्षा रुद्राक्षपोषधो ललितवा शाम्भवा मूर्तिवेदाः रुद्राश्रयरुद्रदोक्त प्रगडे वा न प्रयच्छन्तु शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं बोणजिदानन्दं सुदाशिवमुं भजे मे मयश्च मे प्रियं च मे गामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वसश्च मे वगश्च मे द्रविणञ्च मेयन्ता च मे दत्ता च मे